श्री षोडशगणपतिस्तोत्रम्। प्रथमं बालविघ्नेशं, द्वितीयं तरुणं तथा तृतीयं भक्तविघ्नेशं, चतुर्थं वीरविघ्नकम्, पंचमं शक्तिविघ्नेशं, षष्ठं ध्वजगणाधिपम्, सप्तमं पिङ्गलं देवं, तथा चोच्छिष्टनायकम्, नवमं विघ्नराजेन्द्रं, दशमं शिप्रदायकम्, एकादशं तु हेरम्बं, द्वादशं लक्ष्मीनायकम्, त्रयोदशं महासंज्ञं, भुवनेशं चतुर्दशम्, नृताख्यं पञ्चदशं, षोडशोर्ध्वगणाधिपम्, स्तोत्रं तु विघ्नराजस्य, कथ्यते षोडशात्मकम्, धर्मार्थकाममोक्षार्थं, नराणां येन विद्यते। प्रथमं बालविघ्नेशं, द्वितीयं तरुणं तथा तृतीयं भक्तविघ्नेशं, चतुर्थं वीरविघ्नकम्, पंचमं शक्तिविघ्नेशं, षष्ठं ध्वजगणाधिपम्, सप्तमं पिङ्गलं देवं, तथा चोच्छिष्टनायकम्, नवमं विघ्नराजेन्द्रं, दशमं शिप्रदायकम्, एकादशं तु हेरम्बं, द्वादशं लक्ष्मीनायकम्, त्रयोदशं महासंज्ञं, भुवनेशं चतुर्दशम्, नृताख्यं पञ्चदशं, षोडशोर्ध्वगणाधिपम्, स्तोत्रं तु विघ्नराजस्य, कथ्यते षोडशात्मकम्, धर्मार्थकाममोक्षार्थं, नराणां येन विद्यते। प्रथमं बालविघ्नेशं, द्वितीयं तरुणं तथा तृतीयं भक्तविघ्नेशं, चतुर्थं वीरविघ्नकम्, पंचमं शक्तिविघ्नेशं, षष्ठं ध्वजगणाधिपम्, सप्तमं पिङ्गलं देवं, तथा चोच्छिष्टनायकम्, नवमं विघ्नराजेन्द्रं, दशमं शिप्रदायकम्, एकादशं तु हेरम्बं, द्वादशं लक्ष्मीनायकम्, त्रयोदशं महासंज्ञं, भुवनेशं चतुर्दशम्, नृताख्यं पञ्चदशं, षोडशोर्ध्वगणाधिपम्, स्तोत्रं तु विघ्नराजस्य, कथ्यते षोडशात्मकम्, धर्मार्थकाममोक्षार्थं, नराणां येन विद्यते। प्रथमं बालविघ्नेशं, द्वितीयं तरुणं तथा तृतीयं भक्तविघ्नेशं,
चतुर्थं वीरविघ्नकम् पंचमं शक्तिविघ्नेशम् षष्ठं ध्वजगणाधिपम् सप्तमं पिङ्गलं देवम् तथा चोच्छिष्टनायकम् नवमं विघ्नराजेन्द्रम् दशमं क्षिप्रदायकम् एकादशं तु हेरम्बम् द्वादशं लक्ष्मीनायकम् त्रयोदशं महासंज्ञम् भुवनेशं चतुर्दशम् नृताख्यं पंचदशं षोडशोर्ध्वगणाधिपम् स्तोत्रं तु विघ्नराजस्य कथ्यते षोडशात्मकम् धर्मार्थकाममोक्षार्थम् नराणां येन विद्यते प्रथमं बालविघ्नेशम् द्वितीयं तरुणं तथा तृतीयं भक्तविघ्नेशम् चतुर्थं वीरविघ्नकम् पंचमं शक्तिविघ्नेशम् षष्ठं ध्वजगणाधिपम् सप्तमं पिङ्गलं देवम् तथा चोच्छिष्टनायकम् नवमं विघ्नराजेन्द्रम् दशमं क्षिप्रदायकम् एकादशं तु हेरम्बम् द्वादशं लक्ष्मीनायकम् त्रयोदशं महासंज्ञम् भुवनेशं चतुर्दशम् नृताख्यं पंचदशं षोडशोर्ध्वगणाधिपम् स्तोत्रं तु विघ्नराजस्य कथ्यते षोडशात्मकम् धर्मार्थकाममोक्षार्थम् नराणां येन विद्यते प्रथमं बालविघ्नेशम् द्वितीयं तरुणं तथा तृतीयं भक्तविघ्नेशम् चतुर्थं वीरविघ्नकम् पंचमं शक्तिविघ्नेशम् षष्ठं ध्वजगणाधिपम् सप्तमं पिङ्गलं देवम् तथा चोच्छिष्टनायकम् नवमं विघ्नराजेन्द्रम् दशमं क्षिप्रदायकम् एकादशं तु हेरम्बम् द्वादशं लक्ष्मीनायकम् त्रयोदशं महासंज्ञम् भुवनेशं चतुर्दशम् नृताख्यं पंचदशं षोडशोर्ध्वगणाधिपम् स्तोत्रं तु विघ्नराजस्य कथ्यते षोडशात्मकम् धर्मार्थकाममोक्षार्थम् नराणां येन विद्यते प्रथमं बालविघ्नेशम् द्वितीयं तरुणं तथा तृतीयं भक्तविघ्नेशम् चतुर्थं वीरविघ्नकम् पंचमं शक्तिविघ्नेशम् षष्ठं ध्वजगणाधिपम् सप्तमं पिङ्गलं देवम्
तथा चोच्छिष्टनायकम् नवमं विघ्नराजेन्द्रम् दशमं क्षिप्रदायकम् एकादशं तु हेरम्बम् द्वादशं लक्ष्मीनायकम् त्रयोदशं महासंज्ञम् भुवनेशं चतुर्दशम् नृताख्यं पञ्चदशं षोडशोर्ध्वगणाधिपम् स्तोत्रं तु विघ्नराजस्य कथ्यते षोडशात्मकम् धर्मार्थकाममोक्षार्थम् नराणां येन विद्यते प्रथमं बालविघ्नेशं द्वितीयं तरुणं तथा तृतीयं भक्तविघ्नेशं चतुर्थं वीरविघ्नकम् पंचमं शक्तिविघ्नेशं षष्ठं ध्वजगणाधिपम् सप्तमं पिङ्गलं देवं तथा चोच्छिष्टनायकम् नवमं विघ्नराजेन्द्रम् दशमं क्षिप्रदायकम् एकादशं तु हेरम्बम् द्वादशं लक्ष्मीनायकम् त्रयोदशं महासंज्ञम् भुवनेशं चतुर्दशम् नृताख्यं पञ्चदशं षोडशोर्ध्वगणाधिपम् स्तोत्रं तु विघ्नराजस्य कथ्यते षोडशात्मकम् धर्मार्थकाममोक्षार्थम् नराणां येन विद्यते प्रथमं बालविघ्नेशं द्वितीयं तरुणं तथा तृतीयं भक्तविघ्नेशं चतुर्थं वीरविघ्नकम् पंचमं शक्तिविघ्नेशं षष्ठं ध्वजगणाधिपम् सप्तमं पिङ्गलं देवं तथा चोच्छिष्टनायकम् नवमं विघ्नराजेन्द्रम् दशमं क्षिप्रदायकम् एकादशं तु हेरम्बम् द्वादशं लक्ष्मीनायकम् त्रयोदशं महासंज्ञम् भुवनेशं चतुर्दशम् नृताख्यं पञ्चदशं षोडशोर्ध्वगणाधिपम् स्तोत्रं तु विघ्नराजस्य कथ्यते षोडशात्मकम् धर्मार्थकाममोक्षार्थम् नराणां येन विद्यते प्रथमं बालविघ्नेशं द्वितीयं तरुणं तथा तृतीयं भक्तविघ्नेशं चतुर्थं वीरविघ्नकम् पंचमं शक्तिविघ्नेशं षष्ठं ध्वजगणाधिपम् सप्तमं पिङ्गलं देवं तथा चोच्छिष्टनायकम् नवमं विघ्नराजेन्द्रम् दशमं क्षिप्रदायकम् एकादशं तु हेरम्बम्
द्वादशं लक्ष्मीनायकम् त्रयोदशं महासंज्ञम् भुवनेशं चतुर्दशम् नृताख्यं पञ्चदशम् षोडशोर्ध्वगणाधिपम् स्तोत्रं तु विघ्नराजस्य कथ्यते षोडशात्मकम् धर्मार्थकाममोक्षार्थं नराणां येन विद्यते प्रथमं बालविघ्नेशं द्वितीयं तरुणं तथा तृतीयं भक्तविघ्नेशं चतुर्थं वीरविघ्नकम् पंचमं शक्तिविघ्नेशं षष्ठं ध्वजगणाधिपम् सप्तमं पिङ्गलं देवं तथा चोच्छिष्टनायकम् नवमं विघ्नराजेन्द्रं दशमं क्षिप्रदायकम् एकादशं तु हेरम्बं द्वादशं लक्ष्मीनायकम् त्रयोदशं महासंज्ञम् भुवनेशं चतुर्दशम् नृताख्यं पञ्चदशं षोडशोर्ध्वगणाधिपम् स्तोत्रं तु विघ्नराजस्य कथ्यते षोडशात्मकम् धर्मार्थकाममोक्षार्थं नराणां येन विद्यते प्रथमं बालविघ्नेशं द्वितीयं तरुणं तथा तृतीयं भक्तविघ्नेशं चतुर्थं वीरविघ्नकम् पंचमं शक्तिविघ्नेशं षष्ठं ध्वजगणाधिपम् सप्तमं पिङ्गलं देवं तथा चोच्छिष्टनायकम् नवमं विघ्नराजेन्द्रं दशमं क्षिप्रदायकम् एकादशं तु हेरम्बं द्वादशं लक्ष्मीनायकम् त्रयोदशं महासंज्ञम् भुवनेशं चतुर्दशम् नृताख्यं पञ्चदशं षोडशोर्ध्वगणाधिपम् स्तोत्रं तु विघ्नराजस्य कथ्यते षोडशात्मकम् धर्मार्थकाममोक्षार्थं नराणां येन विद्यते प्रथमं बालविघ्नेशं द्वितीयं तरुणं तथा तृतीयं भक्तविघ्नेशं चतुर्थं वीरविघ्नकम् पंचमं शक्तिविघ्नेशं षष्ठं ध्वजगणाधिपम् सप्तमं पिङ्गलं देवं तथा चोच्छिष्टनायकम् नवमं विघ्नराजेन्द्रं दशमं क्षिप्रदायकम् एकादशं तु हेरम्बं द्वादशं लक्ष्मीनायकम् त्रयोदशं महासंज्ञम् भुवनेशं चतुर्दशम् नृताख्यं पञ्चदशं
षोडशोर्ध्वगणाधिपम् स्तोत्रं तु विघ्नराजस्य कथ्यते षोडशात्मकम् धर्मार्थकाममोक्षार्थम् नराणां येन विद्यते प्रथमं बालविघ्नेशं द्वितीयं तरुणं तथा तृतीयं भक्तविघ्नेशं चतुर्थं वीरविघ्नकम् पंचमं शक्तिविघ्नेशं षष्ठं ध्वजगणाधिपम् सप्तमं पिङ्गलं देवं तथा चोच्छिष्टनायकम् नवमं विघ्नराजेन्द्रं दशमं क्षिप्रदायकम् एकादशं तु हेरम्बं द्वादशं लक्ष्मीनायकम् त्रयोदशं महासंज्ञं भुवनेशं चतुर्दशम् नृताख्यं पञ्चदशं षोडशोर्ध्वगणाधिपम् स्तोत्रं तु विघ्नराजस्य कथ्यते षोडशात्मकम् धर्मार्थकाममोक्षार्थम् नराणां येन विद्यते प्रथमं बालविघ्नेशं द्वितीयं तरुणं तथा तृतीयं भक्तविघ्नेशं चतुर्थं वीरविघ्नकम् पंचमं शक्तिविघ्नेशं षष्ठं ध्वजगणाधिपम् सप्तमं पिङ्गलं देवं तथा चोच्छिष्टनायकम् नवमं विघ्नराजेन्द्रं दशमं क्षिप्रदायकम् एकादशं तु हेरम्बं द्वादशं लक्ष्मीनायकम् त्रयोदशं महासंज्ञं भुवनेशं चतुर्दशम् नृताख्यं पञ्चदशं षोडशोर्ध्वगणाधिपम् स्तोत्रं तु विघ्नराजस्य कथ्यते षोडशात्मकम् धर्मार्थकाममोक्षार्थम् नराणां येन विद्यते इति श्री षोडशगणपतिस्तोत्रम् श्रीगणेशार्पणमस्तु। ओम श्री गणेशाय नमः।